शिवो नाम रूपाभ्यां या देवी सर्वमङ्गलाः त्रयोसां स्त्रुणाक्षां सर्वतो जयमङ्गलम् शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं नवग्नं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानायेकदन्तमुपास्महे तदेव लग्नं तदेव ताराबलं चन्द्रं तदेव लक्ष्मीपदे देवी स्मरामि यत्र योगी कृष्णो यत्र पार्दो दृढतरः तत्र स्मृत्योर्भद्रदिवानि धर्मात्मोह स्मृते सकलकल्याणभाजनिकत्र जेते पुरुषस्तमजं नित्यं सर्वदा कार्येषु सर्वदा नास्ति देशो मङ्गलम् येषां प्रतिस्तो भगवान् मङ्गलाय हरि लाभस्तेषां जयस्तेषां कुतस्तेषां परभवः येषां जीवनस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते देवीं वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ते स्थानो मन्त्रेशमुज्जग्रहणार्थे निर्वागस्नानोपसस्पति यतो ॐ श्री लक्ष्मीनारायणाभ्यां नमः ओम श्री लक्ष्मीनारायणाभ्यां नमः महेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः सजीवृन्दराभ्यां नमः अरुणदेवशिष्टाभ्यां नमः श्री सीतारामभ्यां नमः श्री गौरीशंकरदेवताभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमः ओम गणानान्वा गणपतिं भवामहे कविं कवीनामुपवस्त्रवस्त्रमं ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पदानश्रन्नो दिविश्वेदसादनमय महान्तस्महान्तस्तु वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वदा कार्येषु सर्वदा नास्ति देशो मङ्गलम् ओम हस्तं प्रक्षालय आचमना केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम प्रद्युम्नाय नमः ओम अनिरुद्धाय नमः ओम पुरुषोत्तमाय नमः ओम अदोक्षाय नमः ओम नारसिंहाय नमः ओम अच्युताय नमः ओम जनार्दनाय नमः ओम उपेन्द्राय नमः ओम हरये नमः ओम श्री कृष्णाय नमः ओम श्री कृष्ण परब्रह्मणे नमो नमः उत्तिष्ठन्तु भूतविसाजां यते भूभारकाः एते शमविलोकनं भर्गपस्मारभे ओम भूः ओम भवः ओम महः ओम जनः ओम तपः ओम सत्यं तत्सवित्रवदे यज्ञवर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपो ज्योतिरसोऽमृतं ब्रह्मा वरुणः मम पात्रात् दक्षिणे द्वारा श्री परमेश्वरः उद्दिश्यः श्री परमेश्वरः प्रीत्यर्थं शुभाभ्यां शोभने भवन्ति श्री महाविष्णोराज्ञया सह प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवरः कल्पे वैवस्वतमन्तरेकदिगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णाकावेर्योर्मध्यप्रदेशे श्री गंगा गौरी शंकर देवालये श्री महागणपति देवालये श्री पार्वती देवी देवालये श्री नागेंद्र स्वामी देवालये श्री हनुमत समेतः सीताराम स्वामी देवालये आलय प्रांगण समस्त देवता ब्राह्मणः गुरुचरणः भगवत् सन्निधौ अश्विन वर्तमान व्यवहारिका स्वस्ति श्री चांद्रमणिना श्री विश्वावसुनाम संवत्सर दक्षिणायने कार्तिक मासे शुक्लपक्षे शरदृतौ पंचम्यायां वासराणां वासरः पानवासरः शुभवासरे ज्येष्ठा नक्षत्रे शुभ नक्षत्रे शुभकरणे प्रातःकाल समये शुभ समये शुभ एवत्र विशेषण विशिष्टायां शुभदिनौ श्रीमान शिवदः गोत्रोद्भवस्यः रेविडिचन्द्र भक्तजन सकल गोत्रोद्भवस्यः नाना गोत्रोद्भवस्यः नानानामदेस्यः रेविडिचन्द्र ग्राम क्षेमस्थैर्य धैर्य विजय अभय आयुरारोग्य ऐश्वर्यादि अभिवृद्ध्यर्था वृत्ति विद्या व्यापार पाणि पंट पशु संपद व्यवसाय अभिवृद्धि सिद्ध्यर्था धन धान्य समृद्ध्यार्थं धन कनक वस्तु वाहनादि अभिवृद्धि संयर्थं श्री गंगा गौरी शंकर देवता विग्रहार्थ सिद्ध्यर्थः गोत्रोद्भवस्यः नागळ गोत्रोद्भवस्यः कर्मी महिधर नामदेस्यः अब्बज नामदेस्यः पृथ्वी नामदेस्यः माधवी नामदेस्यः सहकुटुम्बस्यः विसर्ग गोत्रोद्भवस्यः पिंडर कोटेश्वर नामदेस्यः बालकृष्ण सुंदरी देवी नामदेस्यः सहकुटुम्बस्यः पडेसर गोत्रोद्भवस्यः कवल सुब्बाराव नामदेस्यः विजयलक्ष्मी नामदेस्यः गणेश कुमार नामदेस्यः गौतम बाबू नामदेस्यः नागेश्वर नामदेस्यः नलिनी नामदेस्यः अखिलासौजन्य नामदेस्यः गौतमी नामदेस्यः गंगाधर दिलीप नामदेस्यः अकिशेट्टी नामदेस्यः इंद्रावती नामदेस्यः आंजनेय नामदेस्यः शारदा नामदेस्यः मणिकंठ नामदेस्यः सहकुटुम्बस्यः पुट्नोळ गोत्रोद्भवस्यः मोत्र विक्रीडि नामदेस्यः अंगम नामदेस्यः मल्लारेड्डी नामदेस्यः अन्नपूर्णा नामदेस्यः
कोटिरेड्डी नामधेयस्य विजय नामधेयस्य कृष्णारेड्डी नामधेयस्य मंगादेवी नामधेयस्य श्रीनिवास रेड्डी नामधेयस्य पद्मावती नामधेयस्य चिरंजीवी धीरज नामधेयस्य चमलारेड्डी नामधेयस्य सुनीता नामधेयस्य सोमल पुल्लारेड्डी नामधेयस्य मल्लेश्वर नामधेयस्य काकुलि सुब्बारेड्डी नामधेयस्य विजयलक्ष्मी नामधेयस्य सहगणपस्य सरगबलगोत्रोद्भवस्य चरविटि वेंकटेश्वर नामधेयस्य लक्ष्मण नामधेयस्य मट्टय नामधेयस्य नागलक्ष्मी नामधेयस्य चिरंजीवी राकेश नामधेयस्य राजेश्वर नामधेयस्य सुरेश कुमार नामधेयस्य सावित्री नामधेयस्य चिरंजीव स्नेहांश नामधेयस्य मनोरथ नामधेयस्य सहगणपस्य पडिगिसलगोत्रोद्भवस्य कलकत्स्वरा नामधेयस्य कृष्णकुमार नामधेयस्य जानकीराव नामधेयस्य दुर्गाभवानी नामधेयस्य मानसलक्ष्मी नामधेयस्य चंद्रेश नामधेयस्य शरण्य नामधेयस्य वेंकट सुब्रह्मण्य नामधेयस्य कुसुम कुमार नामधेयस्य चिरंजीवी मोहनेश नामधेयस्य दिग्गज नामधेयस्य सहगणपस्य नूरेडगोत्रोद्भवस्य मुड़ियाड नारायण नामधेयस्य जोगी नामधेयस्य चैतन्य नामधेयस्य विष्णुवर्धन नामधेयस्य सहगणपस्य विसर्गोत्रोद्भवस्य पेंटल वेंकटराव नामधेयस्य सुभद्र नामधेयस्य श्रीनिवास नामधेयस्य समर्थि नामधेयस्य चिरंजीवी पवित्र लक्ष्मी गायत्री नामधेयस्य जेवी नंदन नामधेयस्य सहगणपस्य रुद्राळ गोत्रोद्भवस्य गोपिरेड्डी मल्लारेड्डी नामधेयस्य नागलक्ष्मी नामधेयस्य चिरंजीवी वेंकट भार्गवरेड्डी नामधेयस्य सर्वाणी नामधेयस्य सहगणपस्य आत्रेय समुद्रोद्भवस्य वेलकपट्टि श्रीनिवास नामधेयस्य सुधारिणी नामधेयस्य मनोज कुमार नामधेयस्य यशवंत नामधेयस्य सहगणपस्य बलिसर्गोत्रोद्भवस्य मंडा वेंकटरत्न नामधेयस्य नरसिंहमूर्ति नामधेयस्य श्रीश नामधेयस्य चिरंजीवी साईराम नामधेयस्य साई काव्य नामधेयस्य सहगणपस्य विभवलगोत्रोद्भवस्य चिरंजीवी कोटारेड्डी नामधेयस्य सावित्री नामधेयस्य वेंकट सुरेश नामधेयस्य वेंकट नरसिंह नामधेयस्य सहगणपस्य श्री वेंकटरमण फर्टिलाइजर्स ग्रुप ऑफ इंडस्ट्रीज व्यापार नामधेयस्य सहगणपस्य मसुरेड्डी गोत्रोद्भवस्य इंदूरी त्रिपुरेड्डी नामधेयस्य नागेंद्र नामधेयस्य प्रशांत रेड्डी नामधेयस्य पद्मावती नामधेयस्य चिरंजीवी दीक्षित रेड्डी नामधेयस्य सहगणपस्य पडिगिसलगोत्रोद्भवस्य कलकत्ता रामकोटेश्वर नामधेयस्य मंगल नामधेयस्य मणिकंठ नामधेयस्य ऊह नामधेयस्य चिरंजीवी नित्यश्री नामधेयस्य गीतिका श्री नामधेयस्य श्री लक्ष्मी रामांजनेय ब्रोकर्स व्यापार नामधेयस्य वेंकट हनुमान काटन ट्रेडर्स व्यापार नामधेयस्य सहगणपस्य वेंकटगोत्रोद्भवस्य देवति सत्यनारायण नामधेयस्य सुब्बम्म नामधेयस्य वीर वेंकट नागब्रह्म नामधेयस्य गौतमी नामधेयस्य सहगणपस्य श्रीशट्टगोत्रोद्भवस्य मोडपुत्र ईश्वरी नामधेयस्य वेंकट नारायण नामधेयस्य नागमणि नामधेयस्य चंद्रपद्मदर्शी नामधेयस्य लोकेश गुप्त नामधेयस्य सहगणपस्य सूर्यगोत्रोद्भवस्य कालकी राज्यलक्ष्मी नामधेयस्य सुरेश कुमार नामधेयस्य लक्ष्मी कल्याणी नामधेयस्य चिरंजीवी नागलक्ष्मी नामधेयस्य नागचैतन्य नामधेयस्य सहगणपस्य एरडगोत्रोद्भवस्य अन्नारेड्डी चनगैरेड्डी नामधेयस्य वेंकट लक्ष्मण नामधेयस्य राम सुब्बारेड्डी नामधेयस्य लक्ष्मी सुत नामधेयस्य चिरंजीवी गगन नामधेयस्य सहगणपस्य मल्लपुरगोत्रोद्भवस्य मण्डी कोंड नामधेयस्य रमण नामधेयस्य अंजी नामधेयस्य वेंकटेश बाबू नामधेयस्य सहगणपस्य मट्टडगोत्रोद्भवस्य कटार श्री नामधेयस्य नागेंद्र नामधेयस्य चिरंजीवी धनुष नामधेयस्य सहगणपस्य नक्षत्रगोत्रोद्भवस्य ऊरिरेड्डी वेंकटेश्वर नामधेयस्य लिंगम नामधेयस्य महेश नामधेयस्य रम्या नामधेयस्य चिरंजीवी रोहित नामधेयस्य मलिक नामधेयस्य रमेश नामधेयस्य काव्य नामधेयस्य चिरंजीवी ऋषिवर्धन नामधेयस्य भौषिक सारी नामधेयस्य सहगणपस्य गौरारगोत्रोद्भवस्य युर्गु नरसिंह नामधेयस्य भूलक्ष्मी नामधेयस्य वेंकट मोहन कृष्ण नामधेयस्य भवानी नामधेयस्य सहगणपस्य मेगावत बालकृष्ण नायक नामधेयस्य लक्ष्मी भाई नामधेयस्य चिरंजीवी लीला किरण नायक नामधेयस्य सुनी भाई नामधेयस्य मेगावत दाविद नायक नामधेयस्य लक्ष्मी भाई नामधेयस्य सहगणपस्य केलावत गोत्रोद्भवस्य मूडावत मंत्र नायक नामधेयस्य सुनी भाई नामधेयस्य मधु नायक नामधेयस्य सहगणपस्य पवार गोत्रोद्भवस्य जलता सीता भाई नामधेयस्य श्रीनु नायक नामधेयस्य जय भाई नामधेयस्य सोमशेखर नायक नामधेयस्य कार्तिक नायक नामधेयस्य सहगणपस्य रेचतगोत्रोद्भवस्य सेठिपल्ली वेंकटेश लोकेश नामधेयस्य सत्यवती नामधेयस्य लक्ष्मी शरण्यानी नामधेयस्य लज्जा श्रीहरि नामधेयस्य सहगणपस्य अलिचतगोत्रोद्भवस्य पट्टमल्ली कृष्णमोहन नामधेयस्य लक्ष्मी नामधेयस्य प्रेम सागर नामधेयस्य चंद्र नामधेयस्य लक्ष्मण नामधेयस्य सहगणपस्य इरिसट्टगोत्रोद्भवस्य
श्री महालक्ष्मी मर्चेंट व्यापार नामधेयः पेंडाल वेंकट नामधेयः रत्नावली नामधेयः साई वेंकट नामधेयः हारिका नामधेयः सहकुटुंबस्य इलिगोटि गोत्रोद्भवस्य तालिकद्रि संस्मरण नामधेयः कोटेश्वर नामधेयः नागायणी नामधेयः नागलक्ष्मी नामधेयः चिरंजीव यश्विन संजय नामधेयः सहकुटुंबस्य ममाल गोत्रोद्भवस्य वार्कावत बद्धुनायक नामधेयः चंद्रभाई नामधेयः श्रीनायक नामधेयः भागी भाई नामधेयः ब्रह्म नायक नामधेयः पद्मश्री भाई नामधेयः चिरंजीव शिव प्रभु भाई नामधेयः अश्विन भाई नामधेयः महेश नायक नामधेयः सहकुटुंबस्य युगावत गोत्रोद्भवस्य भूक्या चलवाक्य नायक नामधेयः लक्ष्मी भाई नामधेयः चिरंजीव वाक्य नायक नामधेयः आंजनेय नायक नामधेयः ममाल गोत्रोद्भवस्य जनपद गोविंद नायक नामधेयः लक्ष्मी भाई नामधेयः सुरेश नायक नामधेयः अंजी भाई नामधेयः हर्षवर्धन नायक नामधेयः प्रवीण नायक नामधेयः कृष्णा नायक नामधेयः सहकुटुंबस्य अक्षत्र गोत्रोद्भवस्य गुरुविटी सत्य नामधेयः सपम नामधेयः नागेश्वर नामधेयः अंजन नामधेयः चिरंजीव श्रीनिवास नामधेयः श्रीलेख नामधेयः पूजिता नामधेयः मुनिराज गोत्रोद्भवस्य वर्षिटी रघुनाथ नामधेयः वेंकट भद्रया नामधेयः चिरंजीव वर्षित नामधेयः वेंकट साईनाथ नामधेयः पूज्य श्री वेंकट साई श्री व्यापार नामधेयः परमगौड़ गोत्रोद्भवस्य भारती चेंगस्टार नामधेयः अंजन नामधेयः अंजलि नामधेयः हनुमंत नामधेयः वेंकट नामधेयः सहकुटुंबस्य श्रीशट गोत्रोद्भवस्य मोडकोट जय नामधेयः वेंकट सुब्बम्म नामधेयः वेंकट कोटेश्वर नामधेयः वेंकट रमादेवी नामधेयः चिरंजीव सौम्य गायत्री नामधेयः हर्ष स्मिता नामधेयः गायत्री आयुष व्यापार नामधेयः सहकुटुंबस्य चीमन गोत्रोद्भवस्य भूक्या हरिनायक नामधेयः लक्ष्मी भाई नामधेयः वीरशिव मल्लेश नामधेयः जशी भाई नामधेयः सहकुटुंबस्य मत्स्य गोत्रोद्भवस्य नेनावत रामबाबु नायक नामधेयः कवलेश्वरी भाई नामधेयः चिरंजीव गोवर्धन नायक नामधेयः निरंजन नायक नामधेयः रामचरण नायक नामधेयः सहकुटुंबस्य परमगौड़ गोत्रोद्भवस्य भारती नागिनी नामधेयः मल्लेश नामधेयः रामाजी नामधेयः भौमिका नामधेयः निधीश नामधेयः प्रज्ञश्री नामधेयः शिवारेड्डी नामधेयः भारती मल्लारेड्डी नामधेयः मोहन कोटप्प नामधेयः सहकुटुंबस्य वशिष्ठ गोत्रोद्भवस्य कुडुमल शिवराम नामधेयः हनुमाय नामधेयः गोपाल कृष्णमूर्ति नामधेयः सुवर्ण संध्या नामधेयः गोपाल नामधेयः हनुमत कुमार नामधेयः वेंकट सुरेश कुमार नामधेयः श्रीश नामधेयः चिरंजीव अनिरुद्ध नामधेयः वरलक्ष्मी हेमज नामधेयः मधुरी नामधेयः सहकुटुंबस्य आत्रेय गोत्रोद्भवस्य नूतनवाटी महालक्ष्मी नामधेयः वेंकट नाग गोपाल कृष्ण नामधेयः राजेश नामधेयः चिरंजीव श्रीहर्ष नामधेयः आदित्य नामधेयः सहकुटुंबस्य नाना गोत्रोद्भवस्य कुलचर साम्राज्य नामधेयः नरसिंहारेड्डी नामधेयः चंद्रकला नामधेयः रामचंद्रारेड्डी नामधेयः प्रणति नामधेयः चंद्रशेखर नामधेयः वसंत नामधेयः सहकुटुंबस्य परिसर गोत्रोद्भवस्य मंडल वेंकटरत्न नामधेयः नरसिंहराव नामधेयः लक्ष्मी नामधेयः चिरंजीव दिव्या नामधेयः रम्या नामधेयः लावण्य नामधेयः सहकुटुंबस्य परमगौड़ गोत्रोद्भवस्य भारती मध्यरेड्डी नामधेयः अंशुदेव नामधेयः शैलारेड्डी नामधेयः भव्या नामधेयः सहकुटुंबस्य गोवर गोत्रोद्भवस्य बोल सुब्बारेड्डी नामधेयः विजयलक्ष्मी नामधेयः चिरंजीव वेंकट साई हर्षित नामधेयः वेंकट साई प्रणीत नामधेयः सहकुटुंबस्य रामाजी गोत्रोद्भवस्य रविला श्रीनिवास नामधेयः श्रीलता नामधेयः चिरंजीव वैष्णव नामधेयः नवीन कुमार नामधेयः पूर्णम नामधेयः सहकुटुंबस्य उल्ला गोत्रोद्भवस्य आवर वेंकटेश्वरी नामधेयः गोविंद नामधेयः नायिडी नामधेयः रजनी नामधेयः चिरंजीव लोकनाथ रेड्डी नामधेयः देवांग रेड्डी नामधेयः सहकुटुंबस्य अक्षत्र गोत्रोद्भवस्य उरिविडी वेंकटराव नामधेयः श्रीनिवास नामधेयः अनुराधा नामधेयः चिरंजीव नागेश्वर नामधेयः निखिलेश नामधेयः सहकुटुंबस्य अक्षत्र गोत्रोद्भवस्य उरिविडी वेंकटेश्वर नामधेयः श्रीश नामधेयः चिरंजीव लास्य नामधेयः पल्लवी नामधेयः गुरुकुल नामधेयः अनंतोत्तम नामधेयः सहकुटुंबस्य वसुदेव गोत्रोद्भवस्य येसुदेव अभय नामधेयः अंजन नामधेयः अनुषा नामधेयः मणिकंठ नामधेयः सहकुटुंबस्य वसुदेव गोत्रोद्भवस्य वच्चा वेंकटेश्वर नामधेयः भयम नामधेयः येडुगुंडल नामधेयः दंडय नामधेयः भुवनेश्वर नामधेयः नागेंद्र बाबू नामधेयः सहकुटुंबस्य नेपाल गोत्रोद्भवस्य गुरुमुनि अशोक रेड्डी नामधेयः लक्ष्मी नामधेयः चिरंजीव नाग कृष्णारेड्डी नामधेयः देवी सहस्ररेड्डी नामधेयः सहकुटुंबस्य वज्राडी गोत्रोद्भवस्य चोल बोधराज नामधेयः वेंकटम नामधेयः चिरंजीव नागज्योति नामधेयः सहकुटुंबस्य मार्केंडेय गोत्रोद्भवस्य कुल्ली वेंकटेश्वर नामधेयः मणिलक्ष्मी नामधेयः शिवकुमार नामधेयः कोमली कीर्ति नामधेयः सहकुटुंबस्य विपत गोत्रोद्भवस्य येपुरी कृष्णमोहन नामधेयः येपुरी सुरेश नामधेयः सहकुटुंबस्य अस्मिरेड गोत्रोद्भवस्य तिरुवरुडी सुब्बाराव नामधेयः गोपम्म नामधेयः कोटम्म नामधेयः सहकुटुंबस्य
जरणिलगोत्रोद्भवस्यः उज्ज्वलनामदेशः पालकमनामदेशः चिरंजीव अर्जुननामदेशः अशोकवर्धननामदेशः सर्वकुटुम्बस्यः नक्षत्रगोत्रोद्भवस्यः उदुर्गि वेंकटेशनामदेशः भूलक्ष्मीनामदेशः चिरंजीव अंजनामदेशः यशवन्तनामदेशः अर्जुननामदेशः सर्वकुटुम्बस्यः श्यामलगोत्रोद्भवस्यः भंडार सुब्बय्यनामदेशः गोविन्दनामदेशः साईबाबानामदेशः मल्लिकानामदेशः राजुनामदेशः प्रियांकानामदेशः सर्वकुटुम्बस्यः उल्लोटगोत्रोद्भवस्यः पुत्तूरु श्रीनिवासनामदेशः पद्मनामदेशः वेंकट चंद्रशेखरनामदेशः सहकुटुम्बस्यः उत्तराळगोत्रोद्भवस्यः श्यामल आर्यनामदेशः वेंकटेश श्यामल आर्यनामदेशः कुमारनामदेशः वेंकटेश्वरनामदेशः पार्वतीनामदेशः चिरंजीव लीलावतीनामदेशः तन्वीनामदेशः नागिनीनामदेशः नागिमल्लेश्वरनामदेशः नरसिंहनामदेशः सहकुटुम्बस्यः पस्मेळगोत्रोद्भवस्यः तिरुमलगुडि रायनामदेशः कोटेश्वरनामदेशः कोण्डयनामदेशः रेणुकानामदेशः चिरंजीव वेंकटेशनामदेशः प्रणीतनामदेशः मण्डयनामदेशः वेंकटनागमल्लेश्वरनामदेशः सहकुटुम्बस्यः विजयगोत्रोद्भवस्यः करगोल्ल अंकाळनामदेशः अंजमनामदेशः श्रीनामदेशः सुभाषनामदेशः चिरंजीव वेंकटेश्वरनामदेशः श्री लक्ष्मी वैष्णवी देवीनामदेशः नागश्रीराम कृष्णनामदेशः सहकुटुम्बस्यः नवगोत्रोद्भवस्यः पारेटि नारायणनामदेशः राजेश्वरनामदेशः ब्रह्मारेड्डिनामदेशः कल्पनानामदेशः चिरंजीव वेदसंहितनामदेशः धरणिरेड्डिनामदेशः सहकुटुम्बस्यः विष्णुवर्धनरेड्डिनामदेशः ईश्वररेड्डिनामदेशः सहकुटुम्बस्यः उडुगोत्रोद्भवस्यः गोपिरेड्डि रमणारेड्डिनामदेशः अंजमनामदेशः नागिरेड्डिनामदेशः वीरनारायणरेड्डिनामदेशः रेणुकानामदेशः वरुणारेड्डिनामदेशः तुलसीनामदेशः सहकुटुम्बस्यः मुनगारगोत्रोद्भवस्यः पल्ले रमणनामदेशः किरणकुमाररेड्डिनामदेशः रमादेवीनामदेशः चिरंजीव मोक्षरेड्डिनामदेशः वेदिकरेड्डिनामदेशः सहकुटुम्बस्यः मुनगारगोत्रोद्भवस्यः पल्ले अंजिरेड्डिनामदेशः सौजन्यनामदेशः चिरंजीव वेंकट आदित्यकुमाररेड्डिनामदेशः वेंकट अवधिकरेड्डिनामदेशः सहकुटुम्बस्यः नवगोत्रोद्भवस्यः मारेड्डि मकररेड्डिनामदेशः मल्लेमनामदेशः माधवरेड्डिनामदेशः सहकुटुम्बस्यः पैडलिगोत्रोद्भवस्यः गुत्तिर सत्यभावनामदेशः रामलक्ष्मणामदेशः चिरंजीव सत्यनामदेशः पवननामदेशः वेंकटनामदेशः सहकुटुम्बस्यः जयगोत्रोद्भवस्यः तिरुमलगुडि कण्णमनामदेशः हरिदासगोत्रोद्भवस्यः पालेटि सुब्बानामदेशः लक्ष्मीकाव्यनामदेशः कार्तिकनामदेशः माधुरीनामदेशः सहकुटुम्बस्यः नवगोत्रोद्भवस्यः पल्ले गोविंदरेड्डिनामदेशः विजयलक्ष्मीनामदेशः नरसिंहरेड्डिनामदेशः समन्तिनामदेशः चिरंजीव लावण्यनामदेशः कोटिरेड्डिनामदेशः नीलिमानामदेशः नायकनामदेशः वेंकटनामदेशः रंगनायकरेड्डिनामदेशः नवेशनामदेशः भवेशनामदेशः सहकुटुम्बस्यः विपवलगोत्रोद्भवस्यः चिरंजीव कोटेश्वरनामदेशः नागार्जुननामदेशः मुदिराळगोत्रोद्भवस्यः कैवारेड्डिनामदेशः सहकुटुम्बस्यः नागगोत्रोद्भवस्यः कडावुर नायकनामदेशः लक्ष्मणनामदेशः राजमोहनरेड्डिनामदेशः सहकुटुम्बस्यः आर्यगोत्रोद्भवस्यः अन्यरामकृष्णरेड्डिनामदेशः मौलिकानामदेशः चिरंजीव जयश्रीनामदेशः सुधाकरेड्डिनामदेशः जयलक्ष्मीनामदेशः सहकुटुम्बस्यः विजयगोत्रोद्भवस्यः तलगोत्रोड्भवस्यः मंगमनामदेशः वीरांजनेयनामदेशः भाग्यलक्ष्मीनामदेशः चिरंजीव बुरारेनामदेशः आर्यनामदेशः मल्लिकार्जुननामदेशः सहकुटुम्बस्यः पौष्करगोत्रोद्भवस्यः पोदुरि कुलारानामदेशः नागकृष्णनामदेशः चंद्रशेखरनामदेशः अनुप्रियानामदेशः चिरंजीव अभ्यर्थशंभुनामदेशः वेंकट पवनकुमारनामदेशः सुकन्यनामदेशः सहकुटुम्बस्यः निर्गुणगोत्रोद्भवस्यः यच्च वेंकटेशनामदेशः वेंकटरामनामदेशः राजेशनामदेशः सहकुटुम्बस्यः बुधनगुणगोत्रोद्भवस्यः गरणी वेंकट मल्लिकार्जुननामदेशः विजयलक्ष्मीनामदेशः वेंकट गुरुनाथनामदेशः राधिकानामदेशः सहकुटुम्बस्यः नाविलगोत्रोद्भवस्यः मधुरि गोडेश्वरनामदेशः नागलक्ष्मीनामदेशः सरलानामदेशः कौसल्यनामदेशः वरुणिकनामदेशः वेंकटनामदेशः सहकुटुम्बस्यः गतोडिगोत्रोद्भवस्यः कोंका लक्ष्मीनामदेशः कोंका वेंकटेश्वरनामदेशः रमणानामदेशः चिरंजीव भवानीनामदेशः त्रिलोकेश्वरीनामदेशः वैष्णवीनामदेशः सहकुटुम्बस्यः गंधोडिगोत्रोद्भवस्यः कोंका रामनामदेशः आदिलक्ष्मीनामदेशः चिरंजीव विनयनामदेशः आराध्यनामदेशः सहकुटुम्बस्यः चिरारगोत्रोद्भवस्यः सोमल रवीन्द्ररेड्डिनामदेशः शांतिप्रियनामदेशः वेंकटनागलक्ष्मीनामदेशः महेश्वरीनामदेशः सहकुटुम्बस्यः पनिगलगोत्रोद्भवस्यः यदिगलगोत्रोद्भवस्यः नवीन श्रीनामदेशः लक्ष्मणनामदेशः चिरंजीव नागपवननामदेशः सहकुटुम्बस्यः दुर्गावतगोत्रोद्भवस्यः मुख्य रामनायकनामदेशः जुगाभाईनामदेशः श्रीरामनायकनामदेशः साईरेखाभाईनामदेशः सहकुटुम्बस्यः नक्षत्रगोत्रोद्भवस्यः उदुगिरि नागयनामदेशः पोलमनामदेशः सतीशनामदेशः अशोकनामदेशः सहकुटुम्बस्यः श्रीरगोत्रोद्भवस्यः
चित्ता श्रीनिवास नामदेस्यः नागमणिनामदेस्यः चिरंजीव राजशेखरनामदेस्यः करुणाकरनामदेस्यः सहगणपस्यः अरगळगोत्रोद्भवस्यः अन्यपेदवेंकटनामदेस्यः शिवलक्ष्मीनामदेस्यः अमरलिंगारेड्डिनामदेस्यः सुल्तानामदेस्यः चिरंजीव अंशिकनामदेस्यः दीक्षितनामदेस्यः अन्यम् ईश्वरनामदेस्यः सहगणपस्यः अमरिगुलगोत्रोद्भवस्यः गंगिशेट्टी नासरत्ननामदेस्यः नागलक्ष्मीनामदेस्यः रामलिंगेश्वरनामदेस्यः श्रीलक्ष्मीनामदेस्यः चिरंजीव ऋतिकानामदेस्यः हरिहरनामदेस्यः सहगणपस्यः श्रीरामगोत्रोद्भवस्यः सुब्रह्मण्यनामदेस्यः पेरमनामदेस्यः गोपिरेड्डिनामदेस्यः सहगणपस्यः नगुलगोत्रोद्भवस्यः वेदान्तसवेंकटरेड्डिनामदेस्यः सुजातनामदेस्यः सदन्तिनामदेस्यः चन्नकेश्वरनामदेस्यः सहगणपस्यः पट्टेलगोत्रोद्भवस्यः कटारचनकोटेश्वरनामदेस्यः सैलपनामदेस्यः नागराजनामदेस्यः नागमल्लिकार्जुननामदेस्यः सहगणपस्यः मलकरगोत्रोद्भवस्यः पल्लेकुमारेड्डिनामदेस्यः पल्लेकुमारेड्डिनामदेस्यः अंकमनामदेस्यः सहगणपस्यः पुलिगोडगोत्रोद्भवस्यः दुर्गा अखिलनामदेस्यः दुर्गा मैत्रीरेड्डिनामदेस्यः त्रिविक्रमरेड्डिनामदेस्यः सहगणपस्यः वेलुवाडगोत्रोद्भवस्यः यक्कंटि सुब्बारेड्डिनामदेस्यः रामलोकनामदेस्यः सत्यनारायणरेड्डिनामदेस्यः श्रावणनामदेस्यः चिरंजीव हर्षवर्धनरेड्डिनामदेस्यः कैवल्य अमृतवर्षनामदेस्यः सहगणपस्यः श्रीरामगोत्रोद्भवस्यः शेषमनामदेस्यः सोमपुलारेड्डिनामदेस्यः पूर्णनामदेस्यः प्रसन्ननामदेस्यः सहगणपस्यः सानिकुलगोत्रोद्भवस्यः चावि वेंकटरामनामदेस्यः गंगानामदेस्यः चिरंजीव वेंकटलक्ष्मीनामदेस्यः नरसिंहनामदेस्यः वेंकटेशनामदेस्यः विजयरामनामदेस्यः हर्षवर्धननामदेस्यः सहगणपस्यः हस्पेडिगोत्रोद्भवस्यः वत्स वेंकटेशनामदेस्यः सीतमनामदेस्यः सहगणपस्यः उरिविटि गोविंदय्यनामदेस्यः अक्षत्रगोत्रोद्भवस्यः उरिविटि गोविंदय्यनामदेस्यः वेंकटशेषमनामदेस्यः वेंकटप्रसादनामदेस्यः भाग्यलक्ष्मीनामदेस्यः मणिकुमारनामदेस्यः सहगणपस्यः गोंगटि गोविंदरेड्डिनामदेस्यः पापट्टगोत्रोद्भवस्यः गोंगटि गोविंदरेड्डिनामदेस्यः अनितानामदेस्यः वेंकट सुरेंद्ररेड्डिनामदेस्यः सहगणपस्यः तांत्रिकगोत्रोद्भवस्यः काकल नारायणरेड्डिनामदेस्यः बालेनामदेस्यः पाविरेड्डिनामदेस्यः महेंद्ररेड्डिनामदेस्यः सहगणपस्यः ओतगोत्रोद्भवस्यः सिद्धिनारायणरेड्डिनामदेस्यः सलमनामदेस्यः विजयवासरेड्डिनामदेस्यः स्वातिनामदेस्यः चिरंजीव अयश्रेड्डिनामदेस्यः सहगणपस्यः परमगोत्रोद्भवस्यः बालिनायकरेड्डिनामदेस्यः कोटेश्वरनामदेस्यः वीरारेड्डिनामदेस्यः अनितानामदेस्यः श्रीनिवासरेड्डिनामदेस्यः हर्षरेड्डिनामदेस्यः सहगणपस्यः वनरगोत्रोद्भवस्यः बालिरेड्डि येडुमंडलनामदेस्यः अंजपरामदेस्यः आंजनेयनामदेस्यः भारतीनामदेस्यः चिरंजीव अमूल्यनामदेस्यः अनुनामदेस्यः श्री नागमणिकंठनामदेस्यः सहगणपस्यः मस्रेड्डिगोत्रोद्भवस्यः येस्वीन हनुमाननामदेस्यः नागराजनामदेस्यः साईलक्ष्मीनामदेस्यः चिरंजीव श्रीहरिकनामदेस्यः तेजस्वीनामदेस्यः शिवैनामदेस्यः सुंदरमणिनामदेस्यः चिरंजीव भार्गवकीर्तिनामदेस्यः गौतम अक्षयनामदेस्यः सहगणपस्यः पुट्टोळगोत्रोद्भवस्यः मोत्रनागेश्वरीनामदेस्यः मंगमनामदेस्यः सहगणपस्यः क्षेमः स्थैर्यः धैर्यः विजयः अभयः आयुः आरोग्यः ऐश्वर्यादि अभिवृद्ध्यर्थं धर्मार्थकामी मोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थं वृत्ति विद्या व्यापार पाणिपट्ट पशु संपद व्यवसाय अभिवृद्धि सिद्ध्यर्थं धन धान्य समृद्ध्यर्थं धनकनक वस्तुवाहनादि अभिवृद्धि सिद्ध्यर्थः श्री गंगा गौरी शंकर देवता अनुग्रह प्राप्त्यर्थः संपूर्णादि आरोग्य अनुग्रह सिद्ध्यर्थम् ओम सज्जो जात प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनाति भवे भवस्य मां भावोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कलाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः फलप्रबलाय नमः सर्वभूतगमनाय नमः मनोन्मानाय नमः ओम घोरेभ्यो घोरेभ्यो घोरघोरकरेभ्यः सर्वेभ्यो सर्वेभ्यो